ओम नमो नारायण नमः श्री वेंकटेश्वर वज्र कवचम नारायणं परब्रह्मा सर्वकारणकारकं प्रपच्ये वेंकटेशाख्यं तदेव कवचं मम सहस्रशीर्षा पुरुषो वेंकटेश शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाधा आत्मानं मे सदावतु देवदेवोत्तमोपायात् देहं मे वेंकटेश्वरः सर्वत्र सर्वकालेषु मंगां भाजानिरीश्वरः पालयेनां सदा कर्म साफल्यमुनः प्रयच्छतु ययेतद्वज्रकवचमवेज्यं वेंकटेशितुः सायं प्रातः पटेन्नित्यं रुच्युं तरति निर्भयः इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णं ఇది రోజు ఇంటిలో పఠిస్తే చాలా మంచిది. ఓం శాంతి శాంతి శాంతిః.